ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे सर्वादौ वयं सूत्रं पठितवन्तः। विभाषा सुपो बहुच पुरस्तात्तु। यद्यपि विगतपाठे एव अस्य सूत्रस्य आरम्भः अस्माभिः कृतः, तथापि अत्रत्यः अवशिष्टः विचारः अस्माभिः गतपाठे दृष्टः। तत्रापि विशिष्य नाम समर्थानां प्रथमाद्वा इत्यतः वा ग्रहणस्य अनुवर्तनं सम्भवत्येव, तथापि अस्मिन् सूत्रे विभाषाग्रहणं कुतः कृतं तत्र व्याख्यात्रा उक्तं। बहुचः अभावपक्षे पूर्वसूत्रविहित कल्पवादयः भवेयुः। नाम पूर्वसूत्रेण विहिताः ये कल्पवादयः तेषामपि पक्षे प्रवृत्तिः स्यात् एतदर्थम्। अन्यथा महाविभाषया अपवादेन मुक्ते पुनरुत्सर्गः न प्रवर्तते इति सिद्धान्तात् बहुजभावे वाक्यमेव स्यात्, कल्पवादयः न स्युः इति तत्र अस्माभिः विभाषा बहुच पुरस्तात् इति सूत्रविषये कश्चन विशेषः गतपाठे दृष्टः। ततः अनन्तरं तत्र प्रकारवचने जातीयर् इति सूत्रं पठितं। तत्र उक्तं यत् अयं जातीयर् प्रत्ययः प्रकारवति भवति, न तु प्रकारमात्रे। यः तु थाल् भवति सः प्रकारमात्रार्थे भवति इति उक्त्वा तत्र अस्य अर्थः, उदाहरणानि, व्याख्यायां च विद्यमानः विचारः अस्माभिः पठिताः। पटुप्रकारः पटुजातीयः इति तत्र अस्माभिः उदाहरणं साधितं। ततः प्रागिवात् कः इति अधिकारसूत्रम् अस्माभिः अग्रे पठितम्। इवे प्रतिकृतौ इत्यतः प्राक् काधिकारः नाम कप्रत्ययस्य अधिकारः भवति। तत्रैव यदि अव्ययं किमपि वर्तते, सर्वनामशब्दः कश्चन वर्तते, तर्हि तस्य कप्रत्ययः न भवति, परन्तु टेः प्राक् अकच् प्रत्ययः एव भवति इति तत्र अस्माभिः पठितम्। तत्र अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इत्यनेन सूत्रेण सा व्यवस्था ज्ञाता। प्रकृतसूत्रे तिङश्च इत्यस्यापि अनुवर्तनं भवति। ततः सर्वनाम्नां तिङन्तानां च टेः प्राक् अकच् प्रत्ययः स्यात् इति तस्य अर्थः दृष्टः। अकच् इत्यस्य तु अक् इति एतावानेव भागः तत्र स्वीक्रियते। अकारः उच्चारणार्थकः भवति, चकारः तु इतसंज्ञकः भवति। तदनन्तरं सूत्रम् अस्माभिः पठितं कस्य चदः इति। तस्य अर्थः दृष्टः। कान्ताव्ययस्य दकारान्तः आदेशः स्यात् अकच्च। अव्ययं यदि किञ्चन कान्तं वर्तते तर्हि तस्य दकारान्तादेशः भवति, किञ्च अकच् इति प्रत्ययोऽपि तत्र भवति। ततः अज्ञाते इति सूत्रं पठितं। नाम अज्ञातार्थे एतेषु उक्तासु स्थितिषु अथवा तेभ्यः शब्देभ्यः एते प्रत्ययाः भवन्ति। नाम गत अधिकारत्रयेण यः विषयः उक्तः, प्रागिवात् कः, अव्ययसर्वनाम्नाम् अकच् प्राक्टेः, कस्य चदः इति। तत्र अज्ञातार्थे कप्रत्ययो वा अकच् प्रत्ययो वा, कान्तं यदि अव्ययं तस्य दकारान्तादेशः अकच्च इति
एषः विषयः तत्र प्रवर्तते इति भावः। ततः तत्र अस्माभिः उदाहरणं दृष्टं कस्यायम् अश्वः अश्वकः इति। ततः उच्चकैः नीचकैः सर्वके विश्वके इत्यादीनि अन्यानि अपि उदाहरणानि अत्र अस्माभिः विस्तरेण साधितानि। तत्र अग्रे वार्तिकम् एकम् अस्माभिः पठ्यमानं वर्तते। तत्र व्याख्यात्रा विषयः अस्माकं पुरतः उपस्थापितः यत् सर्वनामशब्देषु केचन शब्दास्तु तावत् तादृशाः वर्तन्ते येषु सुबन्तानामेव अकचप्रत्ययः अपेक्षितः, तदा एव इष्टसिद्धिः भवति। केचन च शब्दाः तादृशाः वर्तन्ते सर्वनामशब्दाः यत्र सुबन्तानां न, परन्तु प्रातिपदिकानामेव, अर्थात् सर्वनाम प्रातिपदिकानि यानि वर्तन्ते, शब्दगतानि प्रातिपदिकानि यानि वर्तन्ते, तत्र प्रातिपदिकस्थानि एव प्रातिपदिकस्य एव अकच विवक्षितः। तत्र व्याख्यात्रा उक्तं, नाम सर्वनाम्नः टेः प्राक् अगच् यदि भवति तर्हि तत्र नाम टेः प्राक् अकचि सति, नाम सुबन्तानां टेः प्राक् अकचि सति युवकयोः आवकयोः युष्मकासु अस्मकासु युष्मकाभिः अस्मकाभिः इति अपेक्षितानि रूपाणि न स्युः, परन्तु युवयकोः आवयकोः युष्मासकु अस्मासकु युष्माभकिः अस्माभकिः इत्यादीनि रूपाणि तत्र स्युः। एवं किल। अयञ्च अर्थः सुपः इत्यस्य अनुवृत्त्या लभ्यते, नाम सुबन्तानामेव तत्र अकच भवतु। यदि सुपः इत्यस्य अनुवर्तनं विभाषा सुपो बहुच पुरस्तात्तु इत्यतः न भवति तर्हि तु टेः प्राक् अकच स्यात्। टेः प्राक् यदि अकच स्यात् तर्हि त्वयका मयका इत्यादीनि रूपाणि न स्युः, परन्तु त्वकया मकया इत्यादीनि रूपाणि स्युः, यानि तु नापेक्षितानि। अतः तत्र वार्तिकम् आरब्धं वर्तते। ओकारसकारभकारादौ सुपि सर्वनाम्नष्टेः प्रागकच अन्यत्र तु सुबन्तस्य टेः प्रागकच। अस्य वार्तिकस्य अर्थः अपि अस्माभिः दृष्टः। तत्र गतपाठस्य अन्ते व्याख्यातुः याः पङ्क्तयः अस्माभिः पठिताः ताः अस्य वार्तिकस्य अर्थत्वेन एव अस्माभिः पठिताः आसन्। ताः च पङ्क्तयः इत्थम् आसन्। वार्तिकमिदम् ओकारादौ सकारादौ भकारादौ च सुपि सर्वनाम्नष्टेः प्रागकच अन्यत्र तु सुबन्तस्य एव सर्वनाम्नष्टेः प्रागकच इत्यर्थः इति। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च पाठः तद्धितेषु प्रागिवीयप्रकरणस्यास्य तत्र 10मः पाठः प्रवृत्तः। अधुना तावत् प्रकरणस्यास्य तत्र 11 पाठः अस्माभिः अग्रे आरब्धव्यः वर्तते। 11 अस्मिन् पाठे तत्र यदिदं वार्तिकम् ओकारसकारभकारादौ अस्य विषये अस्माभिः इदानीं पठनीयं वर्तते। अग्रे च उदाहरणानि यानि यानि सम्भवन्ति तेषां
विषये च ज्ञातव्यं वर्तते। किम् अग्रे कथयन् अस्ति व्याख्याता तद्द्रष्टव्यं। कथयति, इदं तु वार्तिकं युष्मदस्मन्मात्रविषयकमेव भाष्ये तथैव उदाहृतत्वात्। नाम युष्मच्छब्दविषये अस्मच्छब्दविषये एतत् शब्दद्वयविषये एव इदं वार्तिकं प्रवर्तते, अन्यत्र न प्रवर्तते। कथयति, अन्येषां नाम तर्हि युष्मच्छब्दः अस्मत्शब्दः इति शब्दद्वयं विहाय अन्ये ये सर्वनामशब्दाः सन्ति तेषां का गतिः? तत्र कथयति, अन्येषां तु सर्वनाम्नां प्रातिपदिकस्य एव टेः प्रागगच् न तु सुबन्तानाम् इति। अतः एव वयं तत्र मूले पश्यामः यत् एतद्वार्तिकस्य उदाहरणत्वेन तत्र युष्मच्छब्दः अस्मच्छब्दः वा गृहीतः वर्तते, अन्ये सर्वनामशब्दाः अत्र न स्वीकृताः। अतः एतस्य वार्तिकस्य प्रवृत्तिः युष्मदस्मच्छब्दविषये एव भवति इत्यपि वयं तत्र बुद्धौ स्थापयेम। ततश्च तत्र अग्रे कथयनस्ति, तेन सर्वकेण इत्यादि सिद्धम् इति। नाम सर्वकेण इति तत्र सर्व इति शब्दात् यदा शब्दस्य यदा अकच् प्रत्ययः कृतः टेः प्राक् तदा एव तत्र सर्वकेण इति सिद्धं। सर्वक टा सर्वक इन सर्वकेन णत्वं सर्वकेण। यदि तत्र ओकारसकारभकारादौ इति कथयामः खलु, वार्तिकेन किमुक्तम्, ओकारसकारभकारादौ सर्वनाम्नः टेः प्रागगच्, अन्यत्र तु सुबन्तस्य टेः प्रागगच्। तर्हि उदाहरणाय ओकारसकारभकारादौ सत्यम्, अन्यत्र नाम विभक्तेः अथवा तृतीयाविभक्तेः एकवचनम् अन्यत्र इति कोटौ एव अन्तर्भवति खलु, वा न वा? अन्यत्र इति टा इति तृतीयाविभक्तेः एकवचनमपि अन्यत्र कोटौ एव अन्तर्भवति। यदि अन्यत्र नाम ओकारसकारभकारादिप्रत्ययभिन्नस्थले, तत्प्रत्ययभिन्नस्थलं किं? टा इति अस्ति। तस्मिन् परतः अपि यदि सुबन्तस्य एव टेः प्रागगच् स्यात् तर्हि सर्वेण इत्यत्र नाम सुबन्तं यद् वर्तते, सुबन्तं किं? सर्वेण इति अस्ति। तत्र णकारोत्तरवर्तीयः अकारः तस्मात् पूर्वमागत्य अकच् तिष्ठेत्। तर्हि का स्थितिः स्यात्? सर्वेण सर्वेणक इति अनिष्टं रूपं स्यात्। सर्वेणक इति रूपं तु कदापि न भवति। अतः तत्र ओकारसकारभकारादिभिन्नप्रत्ययः टा परतः अस्ति चेदपि तत्र मूलप्रातिपदिकस्य सर्व इत्यस्य एव अकच् भवति, न तु सुबन्तस्य। कुतः? भाष्ये तथा सिद्धान्तितत्वात्। नाम इदं वार्तिकं युष्मदस्मच्छब्दसम्बद्धमेव, न तु तदतिरिक्तशब्दसम्बद्धं, न तु तदतिरिक्तसर्वनामशब्दसम्बद्धम् इति भावः। समीचीनम्। इतोपि कथयन् अस्ति, अत एव विभक्तौ परतः किमः कादेशः साकच् कार्थः इति। एवं खलु। न विभक्तौ परतः किमः कः इत्यनेन सूत्रेण क इति आदेशः उच्यते। एवं किल, साकच् कार्थः नाम अकच् सहितः कादेशः भवतु। कादेशः साकच् कार्थः। अत्र व्याख्यातुः अभिप्रायः स्यात्, नाम विभक्तौ परतः किमः कादेशः। आमां, व्याख्यातुः वचनं न इदं भाष्यस्य वचनं वर्तते।
भाष्ये उक्तं वर्तते विभक्तौ परतः किमः कादेशः साकचकार्थः नाम किमः कादेशः यः अस्ति सः अकचसहितत्वं प्राप्नुयात् एतदर्थं सः कादेशः कृतः इति भाष्ये उक्तमस्ति। भाष्ये तत्र कः सिद्धान्तः अस्मिन् विषये प्रकृते इति तु द्रष्टव्यं। कथयति कः कौके इति भाष्यं च सङ्गच्छते। नाम किमः कादेशः साकच् भवति वस्तुतः, नाम अकच् सहितः सः कादेशः अस्ति इति भाष्ये क्वचिदुक्तं वर्तते। तत्र कस्मिन् अनुवर्तने कस्मिन् प्रसङ्गे इदमुक्तं तत्तु द्रष्टव्यं। परन्तु यदा वयम् अत्र भावः एषः अस्ति व्याख्यातुः, यदि वयं तत्र तन्नाम इदं वार्तिकम् ओकारसकारभकारादु इति वार्तिकं तत्र युष्मदस्मच्छब्दसम्बद्धम् एव अस्ति इति सिद्धान्तं स्वीकुर्मः, तदा एव तत्र भाष्यस्य एषा पङ्क्तिः विभक्तौ परतः किमः कादेशः साकचकार्थः कः कौके इति भाष्यं च तदा एव सङ्गच्छते इति। समीचीनम्। अन्यथा तत्र निष्पन्नं यदि रूपं नाम कः इति यद्रूपं सिद्धं तस्मात् यदि अकच् स्यात्, कः इति पदं सम्पन्नं, तस्मात् यदि अकच् स्यात् तर्हि कः इति अन्ते तर्हि कः वर्तते, टिः कः वर्तते। कः इत्यवस्थायां नाम तत्रापि नाम ततः अपि प्राक् तत्र नाम विसर्गादपि प्राक् का स्थितिः भवति, सुबन्तस्थितिः का भवति, कस् इति खलु भवति। सु प्रत्ययः आयाति, तस्य सकारः अवशिष्यते, कस् इति लभ्यते अस्माकं सविधे। तर्हि कस् इत्यत्र टी भागः वर्तते अस् वा न वा। तर्हि सः यः टी भागः वर्तते तस्य अकच् स्यात् वा न वा। अतः तत्र क अक् अस् एवं खलु। आरम्भे ककारद्वयं नैव, क अक् अस्, क अक् अस् कक् अस्, ककस् सस्य ऋत्वविसर्गः सति ककः इति रूपं स्यात्। तादृशं रूपं प्रायः न भवति इति भाष्याभिप्रायः इति चिन्तयामि। कः कौके इत्येव तत्र नाम अकच् सहितानि इमानि एव रूपाणि अवगन्तव्यानि इति भाष्ये सिद्धान्तितम् अस्ति। अतः कृत्वा तत्र प्रकृते भाष्यस्य सङ्गतिः अपि अतः एव भवति। कदा भवति नाम इदम् अयं नियमः यः वर्तते, कः नियमः, ओकारसकारभकारादि, सः नियमः युष्मदस्मच्छब्दविषयकः एव, न तु शब्दान्तरविषयकः इति नियमः यदा अस्माभिः स्वीक्रियते तदैव भाष्यस्यापि अत्र सङ्गतिः भवति इति। अत्र यथामति भाष्यपङ्क्तेः समन्वयनाय प्रसङ्गानुरोधेन व्याख्यातुः च अनुरोधेन यत्तं विस्तरार्थं तु अत्र अस्माभिः भाष्यमेव स्यात् द्रष्टव्यं। समीचीनं। ततः इदानीम् उदाहरणेषु प्रविशति ग्रन्थकारः व्याख्याता च। तत्र यद्यपि मूले पश्यामः तर्हि युवकयोः आवकयोः युष्मकासु अस्मकासु युष्मकाभिः अस्मकाभिः इति क्रमेण उदाहरणानि दत्तानि सन्ति। व्याख्याता तु तत्र
साक्षात् प्रत्युदाहरणविषये चर्चां कुर्वन्नस्ति। अस्तु, तर्हि क्रमशः प्रकृते ओकारप्रत्यये परतः उदाहरणद्वयं दत्तं। युवकयोः आवकयोः ओकारसकारप्रत्यये परतः युष्मकासु अस्मकासु, भकारप्रत्यये परतः युष्मकाभिः अस्मकाभिः इति त्रीणि उदाहरणानि यानि क्रमशः अत्र प्रदत्तानि वर्तन्ते, तानि उदाहरणानि आदायापि वयम् अधुना अत्र चिन्तनं करिष्यामः। यद्यपि तत्र रूपसिद्धौ क्लेशः नास्ति, यतोहि अस्माभिः तत्र नाम शब्दाधिकारप्रकरणे तत्रापि हलन्तप्रकरणनिरूपणावसरे अस्मच्छब्दः युष्मच्छब्दः इत्यनयोः द्वयोः अपि शब्दयोः तत्र विस्तरेण नाम प्रक्रिया दृष्टा वर्तते। तस्यां प्रक्रियायाम् इदमेव तावत् कर्तव्यं वर्तते यत् यः तत्र टिभागः वर्तते तत्र नाम प्रातिपदिकस्य यः टिभागः वर्तते तस्य एव अस्माभिः अकच् विधानं कर्तव्यं वर्तते। यतः ओकारसकारभकारादिप्रत्ययः परतः अस्ति। अतः सम्यक् युवकयोः इति अज्ञातयोः युवयोः इत्येवं रीत्या अत्र विग्रहः कर्तव्यः। यतः षष्ठी द्विवचनस्य अथवा सप्तमी द्विवचनस्य एषः प्रसङ्गः। तदेव ओकारसकारभकारादौ सर्वनाम्नष्टेः प्रागचित्यनेन अन्यत्र सुबन्तस्य इत्यनेन वार्तिकेन प्रकृते अकच टेः एव भवति। एवं खलु युष्मदित्यत्र अद् इति टिभागः भवति। अतः तत्र युष्मकद् इति रूपं नाम इति मूलप्रातिपदिकं तत्र सिद्धं भवति। युष्मकद् इत्यवस्थायां युवावौ द्विवचने इति सूत्रम् अस्माभिः शब्दाधिकारे पठितं। सम्यक्। तेन मपर्यन्तस्य युष्म इत्यस्य स्थाने युव इति आदेशः भवति। युव अद् नैव युव अक् अद् युष्मकद् इति जातं खलु। युव अकद् इति स्थितिः जायते। समीचीनं। तदनन्तरं योचि इत्यनेन दकारस्य स्थाने यकारः क्रियते। एवं किल। युवकय नाम अन्ते यः य भवति युवकय अर्थात् युव अक य इत्यवस्थायाम् ओस् प्रत्ययः परतः भवति। युवकयोस् सस्य ऋत्वविसर्गे सति युवकयोः इति रूपं सिद्धं भवति। इमानि एव सूत्राणि, एषा एव प्रक्रिया समाना अस्ति आवकयोः इत्यत्र। इदमेव वार्तिकं, किञ्च तत्र भेदः एकः एव, अस्मद् इति शब्दः वर्तते। समीचीनं। ततः अग्रे इदमुदाहरणं तु ओकारादौ विभक्तौ परतः अस्माभिः दृष्टम्। अधुना तावत् तत्र सकारादिविभक्तिपरतः उदाहरणम् अग्रे दत्तम् अस्ति। युष्मकासु इति। समीचीनं। तदेव युष्मकद् सु इति तत्र स्थितिः भवति। तत्र तत् नाम टेः एव तत्र अकच् भवति। युष्मकद् तत्र युष्मकद् सु इति स्थितिः जायते। अस्मासु युष्मकासु इति खलु कुर्मः। तर्हि तत्र अन्ते दकारस्य आत्वं भवति। अतः अत्रापि युष्मक आसु सवर्णदीर्घः भवति। युष्मकासु आसर्वनाम्नः इत्यादीनि सूत्राणि च तत्र आत्वविधानार्थं द्रष्टव्यानि अथवा प्रक्रिया शब्दाधिकारे द्रष्टव्या। युष्मकासु इति सिद्धं भवति। तद्वत् साक्षात् अस्मकासु इत्यपि रूपं तत्र सिद्धं भवति।
एवं खलु प्रायः युष्मदस्मदो रणादेशे इति सूत्रं वर्तते, तेन आत्वम् अत्र अवगन्तव्यम्। अस्तु, इदानीं भकारादिविभक्तौ परतः एकम् उदाहरणं पश्यामः। युष्मकाभिः इति अस्ति, तत्रापि नाम टेः पूर्वमेव अकच भवति इति कृत्वा युष्मकद्भिस् इति स्थितिः भवति। तदनन्तरं युष्मदस्मदोरणादेशे तेन दकारः यः वर्तते तस्य स्थाने आकारादेशः भवति। युष्मक आ युष्मकाभिस् सस्य ऋत्वे विसर्गे सति युष्मकाभिः अकचः अभावे युष्माभिः इति साधयामः खलु, तत्र अकच आगत्य युक्तः भवति तावदेव। युष्मकाभिः इति रूपं तत्र सिद्धं भवति। समीचीनम्। एवमेव साक्षात् तत्र अस्मकाभिः इति रूपमपि साधनीयम्। तत्र नास्ति विशेषः प्रक्रियायां, पूर्ववदेव प्रक्रिया तत्रापि भवति। समीचीनं। ततः तत्र अग्रे इदानीं प्रत्युदाहरणविचाराः ये क्रियमाणाः वर्तन्ते तान् पश्यामः। व्याख्याता नैव ग्रन्थकारः पृच्छति, व्याख्याता च तत्र इङ्गितं करोति। त्वयका मयका मूले पश्यन्तु, ओकार इत्यादि किं नाम ओकार सकार भकारादौ इति उक्तं, तत् कुतः? कथयति। इह त्वया मया इति सुबन्तयोः टेः प्रागकच्। त्वया इति सुबन्तं सिद्ध्यति खलु, मया इति च सुबन्तं सिद्ध्यति खलु, तत्र टेः प्रागेव अकच् भवति। अतः त्वया इति सुबन्तं तत्र तिः अस्ति आ, तस्मात् पूर्वम् अकच्। एवं किल, त्वय् अक् आ त्वयका इति रूपं सिद्धं भवति। एवमेव मया इत्यत्रापि सुबन्तस्य टेः प्राक् मयका इति रूपं सिद्धं भवति। ततः व्याख्याता कथयति, प्रातिपदिकस्य टेः प्राग् अकचे तु त्वकया मकया इति स्यादिति भावः। तदेव युष्मकद् अस्मकद् इत्यस्मात् टायां नाम टा प्रत्यये परतः अनिष्टानां रूपाणां प्रवृत्तिः स्यात्, यानि च रूपाणि नापेक्षितानि वर्तन्ते। अनिष्टयोः रूपयोः के ते रूपे इति चेत् एते एव, मयका त्वकया मकया इति अपेक्षितम् अपेक्षा वर्तते। तत्र त्वयका मयका तयोः च अस्माभिः सिद्धिः कृता एव इति एतावान् विशेषः अस्मिन् वार्तिके भवति। इदानीम् अग्रे वार्तिकम् इतोपि अस्माभिः पठनीयं वर्तते। वार्तिकम् अस्ति, व्याख्याता तत्र इङ्गितं करोति, कां वक्तव्य इति मूले पश्यामः। अकच् प्रकरणे तूष्णीमः कां वक्तव्यः इति। अकचः प्रकरणम् अकच् प्रकरणं यत् प्रचलत् वर्तते। ततश्च तूष्णीमः तूष्णीम् इति मकारान्तम् एकम् अव्ययं भवति। कां वक्तव्यः, काम् इति तद् वक्तव्यः नाम वाच्यः नाम प्रत्ययः इति भावः। व्याख्याता कथयति, कां प्रत्ययः इति वृत्तिस्तु चिन्त्य, ओह तर्हि प्रत्ययः नास्ति, एषः आगमः अस्ति। आमां, यतोहि मित्त्वम् अस्य वर्तते इति व्याख्याता कथयन्नस्ति। कथयति, इति वृत्तिस्तु चिन्त्य भाष्ये प्रत्ययशब्दस्य दर्शनात्, नाम भाष्ये काम् इत्यस्य कृते प्रत्ययत्वेन व्यवहारः न कृतः वर्तते। नाम अयं प्रत्ययः अस्ति इति भाष्ये नोक्तम् अस्ति। अतः कथयति, किन्तु मित्त्वात् आगम एव अयम् इति, नाम मित्त्वम् अस्य वर्तते, अतः अयम् आगमः वर्तते इति। 'तदाह मित्वादिति' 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 'तदाह मित्
तत्र मूले कथयति मित्वात् अन्त्यादचः परः। तर्हि तूष्णीम् इत्यत्र अन्त्यः अच् वर्तते, णकारोत्तरवर्ती ईकारः, तस्मात् परतः आगत्य अयं मिदागमः तिष्ठति इति भावः। कथयति अकचोपवादः, नाम अकचिति प्रत्ययस्य अयम् अपवादो भवति। समीचीनम्। उदाह्रियते तूष्णीकाम् इति कथयति अग्रे। तूष्णीम् इति अव्ययस्य ईकारादुपरि का इति आकारान्तः आगमः। तर्हि तूष्णी का म इति सिद्ध्यति अव्ययमिदम्। अतः यः सुप् भवति अत्र तस्य श्रवणं न भवति। अव्ययादाप्सुपः इत्यस्य एव तत्र प्रवृत्तिः भवति। समीचीनम्। अग्रे कथयति, तत्र अग्रे वार्तिकम् एकं वर्तते। वार्तिकम् इत्थम् अस्ति अत्र उच्यमानं। शील इति व्याख्याता इङ्गितं करोति। मूले अस्ति शीले कोमलोपश्च इति। कथयति इदमपि वार्तिकं। शीले इति सप्तम्यन्तं भवति, कः इति तत्र षष्ठ्यन्तं भवति, मलोपः इति प्रथमान्तं भवति, च इति अव्ययं भवति। वार्तिकस्य कः अर्थः इति चेत् कथयति व्याख्याता इदमपि वार्तिकं। कथयति तूष्णीम् इत्यव्ययात्, नाम गतवार्तिकेन सह अस्य वार्तिकस्य तत्र सम्बन्धः वर्तते इति भावः। समीचीनम्। अतः तत्र कथयति यत् तूष्णीम् इति अव्ययात् कप्रत्ययः स्यात्, नाम क इति प्रत्ययः स्यात्, मकारस्य लोपश्च, मकारः यः भवति तस्य लोपः भवति, शीले गम्ये इत्यर्थः। शीलार्थः यदि गम्यमानः स्यात् तदा। सम्यक्। कथयति शीलं स्वभावः, शीलम् अर्थात् स्वभावः इति अर्थे प्रयुज्यते। अग्रे उच्यते तूष्णीका इति। तर्हि तूष्णीम् इत्यस्मात् क प्रत्ययः, तूष्णीं क, मकारस्य लोपः जातः, तूष्णी क। मूले उक्तं तूष्णीं शीलः तूष्णीकः, मौनस्वभावः इत्यर्थः। न मौनं स्वभावः यस्य सः मौनस्वभावः, अतः तूष्णीकः इति। तर्हि इदं विशेष्यत्वेन, विशेष्यनिघ्नत्वेन अयं शब्दः प्रयोक्तुं शक्यते। तूष्णीकः, तूष्णीका, तूष्णीकम् एवं रीत्या। कथयति भाष्ये दीर्घस्य एव प्रयोगादर्शनात्, नाम भाष्ये तत्र तूष्णीक इति प्रयोगे णकारात् परतः दीर्घः एव दृश्यते। एवं खलु प्रयोगदर्शनात् केणः इति ह्रस्वो न भवति, के परतः अणः ह्रस्वः भवति इति वयं पठितवन्तः स्मः। अतः प्रकृते यदि तस्य प्रवृत्तिः स्यात् तर्हि तुष्णिकः इति प्रयोगः स्यात्, तूष्णिकः इति प्रयोगः स्यात्, परन्तु तूष्णीकः इति प्रयोगः अपेक्षितः। अतः भाष्ये दीर्घस्य एव दर्शनात् तत्र तूष्णीकः इति भाष्यप्रयोगसामर्थ्यात् तत्र ईकारः एव स्वीकर्तव्यः। किञ्च इष्टोपि ईकारः एव अस्ति। नाम प्रयोगस्य इष्टिरपि तथैव वर्तते, परन्तु भाष्यवचनसामर्थ्यात् एव अत्र केणः इत्यस्य अप्रवृत्तिः व्युत्पादनीया अथवा कथनीया, प्रतिपादनीया। कथयति अव्ययसर्वनाम्नाम् इत्यत्र तिङश्च इत्यनुवृत्तेः प्रयोजनमाह। नाम तत्र तिङश्च इत्यपि खलु अनुवर्तते, अतः तस्य प्रयोजनं किम् इति आह इति कथयति। किं कथयति पचतकीति इति कथयति। कथयति पचति इत्यत्र इकारात् प्राग् कच्, ककारात् अकारः उच्चारणार्थः। एवं खलु पचति अस्ति, तत्र तदेव अर्थाः ये उक्ताः वर्तन्ते एव।
सद्यः एतावता अज्ञाते इति अर्थः अस्माभिः दृष्टः वर्तते। सम्यक्। तर्हि इकारात् पूर्वम् अकच आगच्छति यदि पचतक इ, पचतकि इति क्रियापदं सिद्धं भवति। कथयति अन्यथा इकारात् प्राक् अकच् प्रत्यये नाम अकचि यदि ककारात् परतः अकारः उच्चारणार्थः न स्यात् तर्हि नाम पचक पचत अक पचतक इ इत्यत्र गुणः स्यात्, तदेव कथयन् अस्ति। आदुगुणे पचतके इति स्यात् इति भावः। पचतके इति अनिष्टं रूपं लभ्येत। ततः तत्र अग्रे नाम किं पचति न ज्ञायते। एतावता अज्ञाते इत्येव खलु अर्थः पठितः अस्ति। न ज्ञायते किं पच्यते। अज्ञातार्थे अयं तिङन्तेभ्योऽपि भवति इति भावः। जल्पतकी इत्यस्ति अग्रे। किं जल्पति न ज्ञायते। कश्चन जल्पनं करोति चेत् तस्य अस्फुटया वाचा अथवा जल्पनमय्या वाचा अस्माकं बोधः न जायते। कथयति जल्पति इत्यस्य टेः प्राक् अकच्, तत्र टेः पूर्वम् अकच् भवति। अतः यथा पचतकि तद्वत् जल्पतकि इत्यपि रूपं तत्र सिद्धं भवति इति भावः। समीचीनं। ततः तत्र अग्रे किं कथयन् अस्ति इति पश्यामः। अग्रे कथयति धिगिदिति। धिगिदिति न धगिदिति मूले अस्ति खलु धकित् इति कथयति। नाम अव्ययानां टेः प्रागकच् इत्यस्य इदानीम् उदाहरणानि अत्र प्रतिपाद्यमानानि वर्तन्ते। कथयति धिक् इति अव्ययस्य टेः प्रागकच् कस्य दश्च, कस्य चदः इत्यस्य सूत्रस्य इदम् उदाहरणम् अत्र अस्माभिः अवगन्तव्यम्। समीचीनं। तर्हि तत्र धिक् इति अव्ययं वर्तते, तद्योगे द्वितीया भवति इति वयं जानीमः। उपसर्पतसोः कार्याद् दिगुपर्यादिषु त्रिषु इति कारकप्रकरणे अस्माभिः पठितम्। अस्तु, यद्यपि द्वितीयायाः प्रसङ्गः नात्र, तत्र अकचः प्रसङ्गः। कथयति धिक् इति अव्ययस्य टेः प्राग् अकच्, तर्हि टीकाः इक् इति, ततः पूर्वम् अर्थात् धकारात् च परं तत्र अकच् भवति। ध अक् इत् धकित् एतावदेव न, तस्य धिक् इत्यस्य यः ककारः तस्य दकारादेशः अपि। तर्हि धग् इत् धगित् इति अकच् सहितम् अव्ययमिदं सिद्धं भवति। तत्रापि यथा यथम् अज्ञातादयः अर्थाः ग्राह्याः। एतावता अज्ञातार्थः पठितः वर्तते। हिरकुत् इत्यस्ति अग्रे। हिरकुत् कथयति हिरुगिति अव्ययस्य नाम कान्तमेव अव्ययं भवति इदं ककारान्तम् इत्यर्थः। कथयति हिरुगित्य इत्यव्ययस्य नाम हिरुक् इति ककारान्तं यदव्ययं वर्तते तस्य टेः प्राग् अकच् कस्य दश्च, नाम टेः प्राक् अकच् भवति, ककारस्य च दकारादेशः भवति इति। समीचीनं। तत्र हिर् अक् उत् ककारस्य गकारः हिर् किमस्ति कस्य दश्च, तथा चेत् मूले आमामां मूले कस्य दश्च इति उक्तं खलु, ककारस्य दकारोऽपि भवति इत्युक्तं खलु। तर्हि धकित् इति यद् गतरूपम् अस्माभिः साधितं तस्य ककारस्य गकारः कुतः न जातः?
ककारस्य स्थाने दकारादेशः, एवम् एवम् एवं। तत्र वावस्थाने इत्यनेन दकारस्य चर्त्वात्, ओ सत्यं सत्यं सत्यम्, अन्ते नाम ककारः तु अन्ते एव लभ्यते खलु, नैव, अन्ते कुतः लभ्यते? धिक् इति अव्ययं वर्तते, सत्यम्, अन्ते एव लभ्यते, अहमेव भ्रान्तः। यतः पुनः यदि प्रक्रियां पश्यामः तर्हि ज्ञायते। धिक् धकित् इत्यत्र यः ककारः वर्तते सः तु अकचः ककारः, एवं किल? अन्ते यः तकारः वर्तते सः दकारादेशानन्तरं लब्धः वर्तते, एवं खलु? यतः धिकिति ककारान्तम् अन्ते ककारः आगतः, तस्य ककारस्य स्थाने दकारादेशः, तदनन्तरं वावसाने इत्यनेन विकल्पचर्त्वेन रूपद्वयं धकित् इत्यपि भवितुमर्हति, धकिद् इत्यपि भवितुमर्हति। धगिद् इति तु नास्ति। नाम अकचः ककारस्य दकारः न, अव्ययस्य ककारस्य दकारः इति भावः। समीचीनम्। एवमेव हिरुक् इत्यत्रापि वर्तते, हिरकुत्, एवं खलु? हिरुक् इति अस्ति, तर्हि उत् उक् इति टिभागः वर्तते, हिर् अक् उक्, हिरकुक्, ककारस्य दकारः, हिरकुद् विकल्पेन चर्त्वेन हिरकुत् हिरकुद् इति रूपद्वयम् अत्र लब्धं भवति। चर्त्वपक्षीयं रूपं ग्रन्थे प्रदत्तं वर्तते। समीचीनम्। ततः तत्र आम्, अस्मिन् वार्तिके अपि नाम एतावता कानिचन वार्तिकानि अपि च यानि सूत्राणि अस्माभिः पठितानि तेषाम् एकमेकम् उदाहरणं, नाम अव्ययसर्वनाम्नाम् अकचप्राक्टेः इत्यस्य च उदाहरणं, कस्य च अधः इत्यस्य चापि उदाहरणम् अस्माभिः पठितम्। अधुना अत्र अग्रे सूत्रं वर्तते कुत्सिते इति। कुत्सित इति शब्दस्य तत्र सप्तमी विभक्तेः एकवचने इदं पदं भवति, कुत्सिते, एकपदात्मकम् इदं सूत्रं भवति। प्रकृते तिङश्च इत्यस्य अनुवर्तनं भवति, किञ्च कस्य चदः इत्यस्मात् कः इत्यपि अनुवर्तते, अकच् सर्वनाम्नाम् अकच् अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इत्यस्मात् अकच् इत्यनुवर्तते। तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इत्येते च अधिकाराः अत्र लभ्यन्ते। ततः सूत्रस्य अर्थः अस्माभिः ज्ञेयः। व्याख्याता कथयति, येन धर्मेण कुत्स्यते वस्तु तद्धर्मयुक्तार्थाभिधायिनः प्रातिपदिकात् स्वार्थे प्रत्ययः स्यात्, एवं खलु? अथवा कुत्सा नाम निन्दा, अथवा कुत्सितं नाम निन्दितं। कुत्सितार्थे गम्यमाने तत्र सुबन्तात् वा प्रातिपदिकान्तात् वा तिङन्तात् वा स्वार्थे कप् प्रत्ययः अकच् प्रत्ययः च भवति। यतोहि एतावता अस्माभिः कप् प्रत्ययः अकच् प्रत्ययश्च पठितः वर्तते। समीचीनं। तदेव येन धर्मेण कुत्स्यते वस्तु, नाम यत्किमपि वस्तु येन धर्मेण कुत्स्यते, नाम निन्द्यते अथवा निन्दा प्राप्यते वस्तुना, तद्धर्मयुक्तार्थाभिधायिनः, नाम तद्धर्मयुक्तः, नाम तद्धर्मेण युक्तः, तद्धर्मस्य विद्यमानता वर्तते यस्मिन् अर्थे, तदर्थाभिधायिनः, तस्य अर्थस्य अभिधायी यः वर्तते, शब्दः अथवा प्रातिपदिकम् अभिधायिनः प्रातिपदिकात् स्वार्थे प्रत्ययः स्यात्, नाम प्रत्ययस्तु स्वार्थे एव इति।
नाम निन्दितार्थः प्रातिपदिके भवति, तर्हि प्रातिपदिकस्य स्वस्य अर्थः कः अधुना? कुत्सार्थः। तस्मात् कुत्सार्थात् अधुना अयं नाम स्वार्थे प्रत्ययः भवति इति कुत्सिते इत्यनेन उच्यते। नाम एतावता ये प्रत्ययाः तत्र अस्माभिः पठिताः, द्वौ एव पठितौ एतावता। तत्र इदं किमित्युच्यते, अकच् किञ्चक् समीचीनं। तर्हि कुत्सायाम् अनयोः प्रवृत्तिः बोध्या इति सूत्रस्य अर्थः सम्यक्तया अस्माभिः गृहीतः। अग्रे कथयति, अव्ययसर्वनाम्नां तु, नाम पूर्वम् अस्माभिः ये केऽपि अधिकाराः पठिताः, या व्यवस्था पठिता सापि अत्र सम्बद्धा भवति, तां स्मारयन् अस्ति। कथयति, अव्ययसर्वनाम्नां तु टेः प्रागकच्। अव्ययं किञ्चन वर्तते, सर्वनामशब्दो वा कश्चन वर्तते, तत्र तु टेः पूर्वमेव अकच भवति इति। कान्तस्य अव्ययस्य दकारश्चान्तादेशः इति भवति इति बोध्यं। तत्रापि यदि कान्तं किमपि अव्ययं वर्तते तस्य दकारान्तादेशः अपि भविष्यति, अकच्च इत्यपि बोध्यं। कथयति, तिङश्च इत्यपि अनुवर्तते, नाम कुत्सितार्थे तत्र तिङश्च इत्यस्यापि प्रवृत्तिः तत्र भवति इति भावः। एवं खलु। उदाहरणं दीयते। आम्, तत्र कुत्सिते नैव कुत्सितः अश्वः अश्वकः इत्यस्ति मूले। अयम् अश्वः कुत्सितः अस्ति, दुष्टः वर्तते, निन्दा अस्ति तत्र। कुतः? कथयति, धावनस्य असम्यक्त्वात् अश्वस्य कुत्सा बोध्या इति। सम्यक् न धावति, यः उपरि उपविष्टः अस्ति तमपि पातयति, अथवा यं मार्गं प्रति नेयः तत्र न गच्छति। सम्यक्तया पाठितः प्रशिक्षितोऽपि वर्तते, परन्तु न ज्ञायते कुतः प्रमादं करोति। अतः अयम् अश्वकः वर्तते। अज्ञाते अपि भवति, आम्, न तत्तु पूर्वं, परन्तु अज्ञाते, आम्, अज्ञाते कप्रत्ययः, अज्ञाते एतावता अस्माभिः कप्रत्ययो पठितो वा? कप्रत्ययः अथवा कप्रत्ययः अग्रे पठ्येत। पठिता खलु, प्रागिवात् कः इति अस्ति एव किल। विधानविशेषः नास्ति तर्हि कप्रत्ययः भवेत्। विशेषविधानं तु अग्रे पठिष्यते। सद्यः कुत्सार्थमेव स्वीकुर्मः। अस्तु, अग्रे सर्वनाम अव्ययतिङन्तानि पूर्वदौ उदाहार्याणि इति। नाम पूर्वं यानि उदाहरणानि अस्माभिः तत्र साधितानि किल, उच्चकैः नीचकैः सर्वके, अथवा युवकयोः आवकयोः, पचतकी जल्पतकी धकितहिरकुत् इत्यादीनि सर्वाणि अपि उदाहरणानि प्राग्वदेव सन्ति। अत्र अर्थे एव विशेषः वर्तते, नाम कुत्सार्थे तानि उदाहरणानि भवन्ति, रूपे तु भेदः नास्ति। समीचीनम्। आम्, अज्ञातार्थे प्रत्ययः पठितः एव खलु, अज्ञाते इत्यत्र एव। कस्यायम् अश्वः, अश्वकः, प्रागिवात् कः इत्यनेन तत्र कः प्रत्ययः विधेयः, एवं खलु। सोऽपि विषयः स्पष्टः। अस्तु, अग्रे कथयति, याप्ये पाशपू इति प्रवृत्तिनिमित्तकुत्सायामेव भवति इति। अग्रे किञ्चित् कथयन्नस्ति। याप्ये पाशप इति, याप्य नाम कुत्सायां तत्र पाशप्रत्ययः इति अग्रे वक्ष्यते इति, प्रवृत्तिनिमित्तकुत्सायामेव भवति। नाम प्रवृत्तिनिमित्तभूता यत्र कुत्सा भवति, निन्दा भवति, तस्यामेव भवति। इदं तु सूत्रम् अप्रवृत्तिनिमित्तकुत्सायाम् इति भाष्ये स्पष्टम् इति। नाम प्रवृत्तिः निमित्तं भवति, कारणं भवति या कुत्सा। प्रवृत्तिः कस्या? कुत्सितक्रिया या काचित् वर्तते तस्याः प्रवृत्तिः अत्र बोध्या।
अतः याप्यपाशप् इति प्रवृत्तिनिमित्तकुत्सायाम् इदं तु सूत्रम् अप्रवृत्तिनिमित्तकुत्सायां नाम प्रवृत्त्यर्थं कुत्सा यत्र निमित्तं न भवति इति भाष्ये अत्र इतोपि अधिकं स्पष्टीकरणं कृतं वर्तते। याप्यपाशप् इत्यत्र इतोपि अस्मिन् विषये प्रवृत्तिनिमित्तत्वम् अप्रवृत्तिनिमित्तत्वम् उक्तं यदि स्यात् तर्हि इतोपि विषयः स्पष्टः भविष्यति। प्रवृत्तिः नाम क्रियागता प्रवृत्तिरेव अत्र विवक्षिता स्यात् इतोपि विस्तारार्थं भाष्यमपि अत्र द्रष्टव्यम्। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रे अत्र सूत्रं वर्तते संज्ञायां कन् इति। संज्ञायाम् इति सप्तम्यन्तं पदं भवति, कन् इति तत्र प्रथमान्तं भवति। व्याख्याता कथयति कुत्सिते इत्यनुवर्तते। नाम कुत्सिते इत्यस्य अनुवर्तनम् अत्र भवति इति भावः। तत्र प्रकृते तदेव कः अकच् नाम प्रागिवात् कः इत्यस्मात् कः अकच् अव्ययसर्वनाम्नाम् अकच् प्राक्टे इत्यस्मात् अकच् गतसूत्रेपि प्रागिवात् कः इत्यनेन एव कः न तु कस्य चदः इति। यदि मया कस्य चदः इति उक्तं स्यात् तत्र तर्हि तत् परिष्करणीयम्। अस्तु, तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् इत्यादयः च अधिकाराः लभ्यन्ते। तत्र तन्नाम महाविभाषायाः तु अधिकारः अस्ति एव। महाविभाषा नाम समर्थानां प्रथमाद्वा इत्यतः वा इति यल्लभ्यते तद्। समीचीनं। किं कथयति व्याख्याता कुत्सिते इत्यनुवर्तते तदाह कुत्सित इति मूले पश्यामः। कुत्सिते कन् स्यात् तदन्तेन चेत् संज्ञा गम्यते। नाम तत्र कन्नन्तेन यदि संज्ञा अवगम्यमाना भवति तदा इति व्याख्याता कथयति। तदन्तेन चेदिति कथयति कुत्सा हेतुसंज्ञा विषये कन् इति यावत्। एवं खलु। नाम कुत्सा हेतुसंज्ञा या भवति तद्विषये कन् प्रत्ययः भवति इति तत्र उच्यते। नैव कुत्सा हेतुकसंज्ञा विषये कुत्सायै कारणं भवेत् या संज्ञा तादृशविषये गम्यमाने कन् प्रत्ययः भवति इति तस्य अर्थः। सरलतया वक्तव्यं निन्दायां गम्यमानायां तत्र संज्ञा अपि गम्यमाना स्यात् कन् प्रत्ययः भवति तावदेव। सम्यक्। शूद्रकः इति तत्र उदाह्रियते। कुत्सितशूद्रः शूद्रकः। अन्यानि अपि उदाहरणानि भवितुमर्हन्ति। यः कोऽपि ब्राह्मणो वा क्षत्रियो वा वैश्यो वा अथवा यः कोऽपि जनः तत्र यदि कुत्सार्थः वर्तते तर्हि निश्चयेन अयं प्रत्ययः अन्येभ्यः अपि प्रातिपदिकेभ्यः भवितुम् अर्हत्येव। राधकः इति। कुत्सितो राधः। राधः नाम सारथिः। सम्यक्तया रथं न चालयति। अतः अत्रापि तत्र कनिसति कन् प्रत्ययः भवति। कनिसति राधकः इति रूपं सिद्धं भवति। समीचीनं। ततः अग्रे कथयति स्वरार्थं वचनं मूले कथयति। नाम कप्रत्ययेन एव सिद्धे कुतः कन् इति चेत् कन् वर्तते नित्। अतः नितः स्वरार्थम् अत्र नाम नित्करणमत्र स्वरार्थं वर्तते। निदाश्रितः स्वरः अत्र प्रवर्तते। स च स्वरः अस्माभिः अग्रे पठिष्यते, अग्रे ज्ञास्यते। समीचीनं। ततः अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रे सूत्रं पठ्यते अनुकम्पायाम् इत्यस्ति। अनुकम्पा इति प्रथमान्तं पदं तस्य षष्ठीविभक्तेः एकवचने अनुकम्पायाम् इति क्षन्तव्यः। सप्तमीविभक्तेः एकवचने अनुकम्पायाम् इति भवति।
समीचीनं। प्रकृते तदेव नाम तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः लभ्यन्ते, तिङश्च इत्यादयः अपि। अग्रे उच्यते सूत्रार्थं कथयन्नस्ति व्याख्याता। अनुकम्पार्थविधायिनः स्वार्थे कस्यादित्यर्थः। अनुकम्पाविधायी यः शब्दः ततः स्वार्थे कप्रत्ययः भवति इति। अग्रे उच्यते अनुकम्पा दया। अनुकम्पा नाम दया इत्युच्यते। अतः तत्र उदाहरणं वर्तते पुत्रकः इति। कोऽर्थः पुत्रकः इत्यस्य तत् कथयन्नस्ति। अनुकम्पितः पुत्रः, विग्रहोऽपि एवमेव अत्र कर्तव्यः। अनुकम्पितः पुत्रः, अतः पुत्र इति प्रथमान्तात् अनुकम्पायां तत्र कनि सति नैव कप्रत्ययः एव अस्ति, अत्र कन् नास्ति। कप्रत्यये सति पुत्रकः इति रूपं सिद्धं भवति। समीचीनम् इति एतावान् विशेषः अस्मिन् वर्तते। तर्हि पश्यन्तु, अस्माभिः अज्ञातार्थः पठितः, कुत्सितार्थः पठितः, अनुकम्पार्थः च पठितः। एषु अर्थेषु एते प्रत्ययाः भवन्ति अकचकादयः। अस्तु, अग्रे सूत्रं वर्तते नीतौ च तद्युक्तात् इति। सूत्रस्य अर्थः अत्र द्रष्टव्यः। नीतौ आदौ पदच्छेदं पश्यामः। इति सप्तम्यन्तं पदं भवति। एवं खलु च इति अव्ययपदं भवति। तद्युक्तात् इति। तया युक्तः तद्युक्तः। तया कया? यतोहि पूर्वं तत्र अनुकम्पा इति वर्तते। एवं किल? अतः तच्छब्देन अनुकम्पा अत्र ग्राह्या। नीतिः नाम सामदामदण्डभेदादयः एते भवन्ति खलु, सा नीतिः इत्युच्यते। यथा राजनीतिः भवति, तत्र सामदामादयः सर्वेपि आश्रीयन्ते, तद्वत्। तद् अग्रे सूत्रार्थकरणसमये अथवा उदाहरणानि यदा वयं द्रक्ष्यामः तदा च एतेषां विषयाणां स्पष्टता भविष्यति। प्रकृते अनुकम्पायां तिङः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः लभ्यन्ते। कथयति व्याख्याता इङ्गितं करोति सामदानादीति। मूले पश्यन्तु, सामदानादिरूपा नीतिः। शास्त्रेषु तत्र नीतिः नाम का इति तस्याः स्वरूपं किञ्चन निश्चितं भवति। सामदामदण्डभेदः नाम एवं रीत्या आचरणीयं। सा नीतिः नाम कश्चन नियमविशेषः अथवा कश्चन सार्वजनिकः सार्वजनीनो वा विधानविशेषः अथवा कश्चन युक्तः तत्र व्यवहारविशेषः वा। समीचीनं। व्याख्याता कथयति आदिना भेददण्डयोर्ग्रहणं नाम मूले ग्रन्थकारेण उक्तं खलु सामदानादिरूपा, तर्हि सामदानदण्डभेदाः इत्युच्यते खलु। अतः दण्डभेदयोः अपि अत्र ग्रहणं कर्तव्यं। समीचीनम्। अग्रे कथयति तद्युक्तात् इत्येतद्व्याचष्टे नाम तद्युक्तात् नाम किं तस्य व्याख्यानं करोति। अनुकम्पायुक्तादिति मूले पश्यामः। तत्र तस्यां गम्यमानायां या नीतिः या वर्तते तादृशनीतेः अर्थे गम्यमाने अनुकम्पायुक्तात् कप्रत्ययः स्यात्। अनुकम्पायुक्तः यः शब्दः अथवा अनुकम्पार्थयुक्तः यः शब्दः, तस्मात्
कप् प्रत्ययः भवति इति सूत्रस्य अर्थः। व्याख्याता कथयति अव्ययसर्वनाम्नां टेः प्राक् इति चानुवर्तते कस्य च दः इति च इति। नाम ते सर्वेपि अर्थाः अत्र स्वीकर्तव्याः। समीचीनम्। अद्य तावत् अस्य सूत्रस्य वयम् अर्थमेव अत्र पश्यन्तः स्मः। एतस्य सूत्रस्य उदाहरणानि यानि वर्तन्ते तेषां विषये अग्रिमे पाठे वयं चिन्तनं करिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य अस्माकं क्रमे 11 पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।